ॐ श्रीरवि महाग्रह कवचम् पार्वत्युवाच ॐ देवदेवः महादेव सृष्टिस्थित्यान्तकारकम् कथयस्वः महादेवः श्रीसूर्यं कवचं प्रभो। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि सूर्यस्य कवचं प्रिये पठित्वां धारयित्वा च सर्वबाधा विनश्यति। ॐ अस्य श्री सूर्यग्रहकवचस्य महादेव ऋषिः गायत्री छन्दः श्री सूर्यो देवता सूर्यग्रहरिष्टप्रशमनार्थे पाठे विनियोगः। ॐ अं सूर्यो हृदयं पातु रं पातु मस्तकं मुदाः। ॐ शिखा पातु मे सूर्यं ऐं पातु दीनकुन्ममाः। ॐ नेत्रे मे सदा पातु सर्वाङ्गदिवाकरः इति ते कथितं देवी कवचं परमाद्भुतं पठित्वा धारयित्वा च सूर्यारिष्टप्रणश्यति। इदं कवचमज्ञत्वं पूजा होमं करोति यः सुरश्चरणुदानश्च कपादी च महेश्वरः सर्वं निष्फलमाप्नोति इष्टोऽपि कष्टदूरवीः। लिखित्वार्भुजपत्री च जावकीन वरानवे त्रिशूल्याहमूलसंयुक्तं ताम्रस्थं धारयेद्यदि कुष्ठरोगादिनाशश्च वर्षमध्ये प्रजायते। यो नरः सूर्यवारे च प्रातः सायं पठन्नुदाः तस्य रोग्यं महेशानि जायते नात्र संशयः। श्री श्री साधु शङ्करिणी तन्त्रे हर पार्वती संवादे श्री सूर्यो कवचं सम्पूर्णम्। श्री अर्कार्पणमस्तु।